अभिवादे अहमस्मि नारायण दत्तमिश्रः। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ प्रमुखाः वार्ताः। राजधान्यां दिल्ल्यां भाजपा इति दलं सम्भालयेत् प्रशासनम् उत पुनरपि केजरीवालः एव? अद्य भवेत् स्पष्टम्। प्रातः 8 वादनात् समारब्धा स्यात् मतगणना। दिल्ल्यां सुदृढ़ सुरक्षा व्यवस्था पुरस्सरम् 19 केन्द्रेषु आयोजिता स्यात् मतगणना। प्रथमं प्रैषमतपत्राणां भवेत् गणना। मध्याह्नं यावत् स्थितिः भवेत् स्पष्टा इति अनुमीयमानम्। दिल्ली विधानसभायाः समेषाम् अपि तत्र 70 आसनानि अभिलक्ष्य मतगणना सम्बद्धं प्रसारणं डीडी न्यूज़ वाहिनीतः वैधं विश्वसनीयं च परिणामं प्रकाशयितुं डीडी न्यूज़ वाहिन्याः केन्द्रं सर्वथा सज्जम्। दिल्ल्यां मतगणनायाः प्राक् आप भाजपा इति दलद्वयस्य मध्ये आरोप-प्रत्यारोपक्रमः। आप इति दलस्य क्रय-विक्रयपरम् आरोपम् अभिलक्ष्य भाजपादलेन कथितं पराजयभयमानसा किंकर्तव्यविमूढाः सन्ति जाताः आपदलीयाः नेतारः। केन्द्रीय वित्तमन्त्रिपदासीना निर्मला सीतारामन्वर्या अद्य आरबीआई इत्येतस्य निदेशकमण्डलं सम्बोधयेत्। आयकरव्यवस्थायां प्रदत्तसौविध्यं समेत्य साधारणार्थसङ्कल्पप्रस्तुतिपरकेषु विषयेषु भवेत् चर्चा। साम्प्रतं वार्ताः विस्तृतीकृताः। संसदः अर्थसङ्कल्पसत्रम् अभिलक्ष्य प्रवर्तिते चर्चासत्रे गतदिने अपि सदनद्वयं कार्यतत्परं दृष्टिं गतम्। उभयोः सदनयोः प्रश्नकालः सुचारुतया सञ्चालितं गतः। तत्रैव मन्त्रालयसम्बद्धानां प्रश्नानां प्रशासनपक्षतः उत्तराणि अपि प्रदत्तं गतानि। ध्येयास्पदमस्ति यत् राष्ट्रपतेः सम्बोधनम् आश्रित्य समाचरितायाः चर्चायाः अनन्तरं साम्प्रतं द्वयोः अपि सदनयोः अर्थसङ्कल्पविषये चर्चा समारब्धा। अत्र प्रशासनपक्षतः अनेके सदस्याः सहभागितां कृतवन्तः। नवदिल्ल्यां प्रधानमन्त्रिणः नरेन्द्रमोदिनः अध्यक्षतायां केन्द्रीयमन्त्रिमण्डलीयं समुपवेशनं ह्यः अनुष्ठितम् अभवत्, यत्र स्किल इंडिया इत्येतया योजनया स्वच्छताकर्मचारिभिः दक्षिणतटवर्ति रेल सौविध्येन च सम्बद्धाः महत्त्वपूर्णाः अनेके निर्णयाः अभ्युपगताः। प्रधानमन्त्री नरेन्द्र मोदी दृश्यश्रव्य प्रणालिकया भारतस्य अथ जगतः प्रसिद्धैः शीर्षस्तरीयैः जनैः समं संवादं साधितवान्। एते गणमान्याः वेब्स् इत्येतस्य शिखरसम्मेलनस्य परामर्शकमण्डलस्य प्रतिनिधिभूताः सन्ति। एतेषु सुन्दर पिचाई, सत्या नडेला, अमिताभ बच्चन, शाहरुख खान, चिरंजीवी, मोहनलाल, रजनीकांत, आमिर खान, AR रहमान, अक्षय कुमार, रणवीर कपूर, दीपिका पादुकोण, मुकेश अंबानी, आनंद महेंद्रा इत्येतान् समेत्य अन्ये अपि जनाः सम्मिलिताः सन्ति। अत्रान्तरे प्रधानमन्त्री उक्तवान् यत् परामर्शकमण्डलस्य सदस्याः पृथक् पृथक् क्षेत्रेभ्यः समागताः प्रतिष्ठिताः जनाः सन्ति, यैः न केवलं निजसमर्थनम् आव्रेडितं प्रत्युत भारतं वैश्विकमनोरञ्जनकेन्द्रत्वेन निर्मातुं बहुमूल्यपरामर्शान् अपि एते प्रदत्तवन्तः। अत्र संवादक्रमे केन्द्रीयमन्त्री अश्विनी वैष्णवः अपि उपस्थितः आसीत्। प्रधानमन्त्री नरेन्द्र मोदी फेब्रुवरी मासस्य 12 दिनाङ्के संयुक्तराज्यामेरिकादेशं गमिष्यति। विदेशसचिवः विक्रम मिस्री इत्येषः उक्तवान् यत् प्रधानमन्त्रिणः द्विदिनात्मिकी एषा यात्रा भारत-संयुक्तराज्यामेरिकादेशयोः द्विपक्षीयसम्बन्धान् सुदृढान् करिष्यति। अवधेयमस्ति यत् निजयात्रा प्रसंगे प्रधानमन्त्री मोदी संयुक्तराज्यामेरिकादेशस्य राष्ट्रपतिं डोनाल्ड ट्रम्प इत्येतमपि मेलिष्यति। Prime Minister will hold a bilateral meeting with President Trump in both the restricted and delegation level formats.
Senior US administration figures are expected to call on Prime Minister during the visit, and the Prime Minister will also have the opportunity to interact with business leaders and with members of the Indian community. ध्यातव्यमेतत् यत् संयुक्तराज्यामेरिकादेशस्य यात्रायाः प्राक् प्रधानमन्त्री नरेन्द्रमोदी फ्रान्सदेशं गमिष्यति। तत्र असौ फ्रान्सदेशस्य राष्ट्रपतिना इमैनुअल मैक्रों इत्येतेन सह AI एक्शन समिट इत्याख्ये शिखरसम्मेलने सहाध्यक्षतां करिष्यति। मिस्री इत्येषः सूचितवान् यत् फ्रान्सदेशस्य यात्रावधौ प्रधानमन्त्री नरेन्द्रमोदी काटाराचे इत्येतस्य नाभिकीयतापोत्पादकस्थलस्य अपि यात्रां विधास्यति, यत्र भारतं सहभागित्वं भजते। Prime Minister will co-chair this AI Action Summit alongside President Macron of France. We expect that a leaders' declaration will be adopted at this summit. The Prime Minister and President Macron will address the India-France CEOs Forum. On the 12th of February, the two leaders will together visit the Mazarg War Cemetery, and this will be an opportunity for both leaders to pay tribute to the sacrifices made by Indian soldiers during the First World War. Two leaders will also take this opportunity to jointly inaugurate the newest Consulate General of India in Marseille. तावत् दिल्ली विधानसभा निर्वाचन प्रक्रियानुगुणं मतदानात् परम् अद्य मतगणना जायेत। अर्थात् अद्य दिल्ली जनादेशः सर्वसमक्षम् आगच्छेत्। दिल्ल्याः 70 आसन्देषु मतगणनार्थं 29 केन्द्राणि निर्मितानि सन्ति। तावत् निर्वाचनायोगेन मतगणना प्रक्रियां भद्रतरां विधातुं विशेषव्यवस्था समुपपादिता अस्ति। एतन्मध्ये सर्वाणि अपि दलानि स्वस्वविजयस्य समुद्घोषणां कुर्वन्ति। तावत् दिल्ली विधानसभा निर्वाचन परिणामाः प्रतीक्षमाणाः सन्ति। रिजर्व बैंक इत्येतस्य मौद्रिकनीतिसमितेः विशिष्टम् उपवेशनं ह्यः जातम्। उपवेशनानन्तरं रिजर्व बैंक इत्येतस्य शासनाध्यक्षः संजय मल्होत्रा इत्येषः अधिकोषव्यवस्थापनार्थं पृथग्रूपेण अन्तर्जालसेवासमारम्भणाय समुद्घुष्टवान्। आङ्किकीय धनादानप्रदानपरं विवर्धमानं सुरक्षाविरहिप्रकरणं ध्यात्वा एषः निर्णयः अभ्युपगतः। संजय मल्होत्रा इत्येषः इतोपि उक्तवान् यत् अन्तर्जालसम्बद्धं सकलमपि अवैधाचारं निरोद्धुं रिजर्व बैंक इत्येतत् भारतीयेभ्यः अधिकोषसमवायिभ्यः bank.in इति अन्तर्जालसेवासङ्केतविशेषमपि समारभेत इति। The Reserve Bank shall implement the bank.in exclusive internet domain for Indian banks. Registration for this domain name will commence from April this year. This will help avoid banking frauds. This will be followed by the fin.in domain for the whole of the financial sector. तावत् RBI इत्येतेन अनुष्ठिते ह्यः उपवेशने जनहितम् उद्दिश्य इतोपि अनेके निर्णयाः अभ्युपगताः। अत्रान्तरे निक्षेपमितिम् अवलम्ब्य गृहीते निर्णये 25 अल्पतायाः घोषणा प्रकाशितं गता, येन सर्वविधेषु वित्तकोषगतेषु ऋणेषु कुसीदप्रातिशत्ये अल्पता आपादिता भवेत्। ध्येयास्पदमस्ति यत् निक्षेपमितिः तादृशी मितिः यदाधारेण यत्र वाणिज्यिकाधिकोषाः केन्द्रीयाधिकोषेभ्यः धनराशिं ऋणत्वेन प्राप्तुं तत्र शक्नुवन्ति। कर्णाटकस्य बेङ्गलूरुनगरस्थे यलहंका क्षेत्रीये वायुसेनास्थानके फेब्रुवरी मासस्य 10 दिनाङ्कतः 14 दिनाङ्कं यावत् ऐषमः एरो इण्डिया इत्याख्यस्य प्रदर्शनविशेषस्य कार्यक्रमस्य 15 संस्करणम् आयोजितं स्यात्, यदर्थं सर्वतः सज्जता जातप्राया अस्ति। अत्र कार्यक्रमे रक्षाक्षेत्रेण सह सम्बद्धाभिः प्रदर्शनीभिः सह भारतीयवायुसेनया अथ अन्यप्रतिभागिभिः वायव्यप्रदर्शनमपि अनुष्ठितं स्यात्। एतद् उद्योगक्षेत्रीयान् वैश्विकप्रमुखान् अनेकमहनीयसमवायान् च समेत्य सम्बद्धक्षेत्रीयाणि विचारमण्डलानि अपि एतस्मिन् प्रदर्शनीविशेषे प्रतिभागं कुर्युः। अथ महाकुम्भसम्बद्धाः वार्ताः।
बिहारस्य राज्यपालः आरिफ मोहम्मद खान वर्यः महाकुम्भक्षेत्रस्य अरैलघट्टे गङ्गानीराजनं विधाय अनेकतायाम् एकतायाः सन्देशं प्रायच्छत्। आरिफ मोहम्मद खान वर्यः तत्र महाकुम्भस्थले उक्तवान् यत् सार्वभौमिकतत्त्वानां समावेशनात्मकतथ्यानां च सङ्गमस्वरूपा हि भारतस्य संस्कृतिः इति। तदनुसारं महाकुम्भे वैविध्यं प्रति सम्मानभावेन सह स्वीकार्यता अपि सर्वतः अनुभूयमाना अस्ति। वस्तुतः एषा एव भारतीया संस्कृतिः, एतदेव च महाकुंभ पर्व इति। भारत की जो सार्वभौमिक समावेशी संस्कृति संगम नाम है। अब दो एक तरह की चीजें हों उनका संगम नहीं होता है। जो थोड़ी सी जिसमें विभिन्नता होती है वो जब मिलते हैं उसको संगम कहा जाता है। तो भारत की संस्कृति तो सार्वभौमिक है, ये इसमें सम्मान है, स्वीकार्यता है विविधता के लिए, लेकिन ये मानती है कि ये विविधता केवल सामने से नजर आने वाली है, हर कोई आपका अपना विस्तार है। ये भारतीय संस्कृति का मूल है और ये कुंभ जो है का पर्व ये उस संस्कृति का प्रतीक है। सूरजकुण्डस्थितम् अन्ताराष्ट्रियशिल्पमेलकं ह्यः प्रभृति समारब्धम्। हरियाणाराज्यस्य फरीदाबादनगरे समायोज्यमानम् एतद् मेलकम् अतिशयप्रसिद्धिं भजते। फेब्रुवरी मासस्य 7 दिनाङ्कतः 23 दिनाङ्कं यावत् आयोज्यमाने एतस्मिन् अन्ताराष्ट्रियशिल्पमेलके ओडिशा मध्यप्रदेशौ विषयवस्तुभूते राज्यस्वरूपे उद्घुष्टे स्तः। बिम्स्टेक् इत्याख्यस्य समूहविशेषस्य सदस्यदेशान् समेत्य 40 संख्याकानां देशानाम् आहत्य 600 संख्याकाः प्रदर्शकाः अत्र प्रतिभागितां भजमानाः सन्ति। मेलके च अत्र 1200 संख्याकानि वस्तुप्रदर्शनपराणि फलकानि अपि वैशिष्ट्यं भजमानानि सन्ति, यतः जगतः अनेकदेशानां कला, संस्कृति, भोजनादि व्यवस्थाः अपि जनसम्मुखं समायान्ति। मेलकसमायोजनावधौ तावत् कलाकारैः अनेकप्रस्तुतयः अपि समुपस्थापयिष्यन्ते इति अवधेयास्पदम्। सूरजकुण्डस्थितस्य अन्ताराष्ट्रियशिल्पमेलकस्य उद्घाटनसमारोहे केन्द्रीय संस्कृतिपर्यटनमन्त्री गजेन्द्र सिंह शेखावतः उपस्थितः आसीत् तथा समापनसमारोहे तत्रत्ये विदेशमन्त्री डॉक्टर एस जयशङ्करः मुख्यातिथित्वं भजेत इति अवधातव्यम्। एतद्धि वार्तासंस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।